श्रीगुरुभ्यो नमः। स्वागतं सर्वेभ्यः। इदानीं वाच्यार्थे विधिरूपे प्रतीयमानः अनुभयरूपः यथा भवति इत्येतत् पश्यामः। वाच्यार्थे विधिरूपे सति प्रतीयमानः विधिरपि न भवति, प्रतिषेधोपि न भवति इत्यर्थः अनुभयरूपः इत्यस्य। तस्य उदाहरणम् अस्ति एतत् व्रज ममैवैकस्या भवन्तु निश्वासरोदितव्यानि मा तवापि तया विना दाक्षिण्यहतस्य जनिषत। व्रज मम एकस्याः एव निश्वासरोदितव्यानि भवन्तु तया विना दाक्षिण्यहतस्य तवापि मा जनिषत इति अन्वयः। वाच्यार्थे विधिरूपे निषेधरूपो वा व्यङ्ग्यार्थः केवलं विपरीतार्थकः न भवति, अपि तु तद्भिन्नरूपोऽपि भवति। अस्मिन् उदाहरणपद्ये वाच्ये विधिरूपे सति व्यङ्ग्यार्थः विधिनिषेधाभ्यां भिन्नः अस्ति। निश्वासरोदितव्यानि, निश्वासपूर्वकं रोदनं तत्र क्रियते तया विना मां विहाय अन्या या प्रेमिका वर्तते तया विना दाक्षिण्यहतस्य। दाक्षिण्यं नाम परच्छन्दानुवर्तित्वमित्यर्थः। अन्येषां मनसि यथा वेदनादिकं दुःखादिकं न जायते तथा वर्तनं क्रियते चेत् तद् दाक्षिण्यमित्युच्यते। परन्तु एषः दाक्षिण्यहतः, दाक्षिण्यं नास्ति अस्मिन्। अत्र वस्तुतः अयं भावः, अन्यया नायिकया तव सम्बन्धः न प्रामादिकः, अपि तु गाढानुरागाद् वर्तते, येन अन्याद्रं मुखरागः तव गोत्रस्खलनादि च मुहुर्मुहुः भवति। मम पार्श्वे तव स्थितिः पूर्वकृत अनुपालनात्मना वचनेन न तु प्रेम्णा अथवा स्वभावतो वा न। एवं भूतस्य तव अपि मम इव निश्वासरोदितव्यानि मा स्युः। तत् केवलं ममैव भवतु इति सा वदन्ती अस्ति। अत्र नायकः शठः विद्यते, वञ्चकः, यः पूर्वस्यां रागाभिनयं करोति। वस्तुतः रागः नास्ति, अनुरागः नास्ति, तथापि रागः अस्ति इव अभिनयं करोति, परन्तु हृदयेन अन्यस्याम् अनुरक्तः अस्ति। गूढविप्रियकृत् शठः इति शठस्य लक्षणमस्ति। गूढतया विप्रियं करोति, विप्रियं कुर्वन्नस्ति मम कृते इति सा न जानाति, यतोहि बहिः तद् न दर्शयति सः। तादृशः वर्तते अत्र नायकः। नायिका अत्र खण्डिता नायिका। तस्याः लक्षणं साहित्यदर्पणे एवम् उक्तम्। पार्श्वमेति प्रियो यस्याः अन्यासंभोगचिह्नितः सा खण्डितेति कथिता धीरैरीर्ष्या कषायिता। यस्याः नायकः अन्यया कृतेन संभोगजन्यचिह्नेन चिह्नितः पूर्वायाः पार्श्वम् आयाति, येन नायिका ईर्ष्याकलुषिता भवति, सा खण्डिता नायिका इति उच्यते। अत्र कश्चित् शठः नायकः उपपत्नीं प्रति बद्धादरः, पूर्वां परिणीतामपि यथा कथञ्चित् तोषयितुं प्रयतते। कदाचित् परिणीतपूर्वायाः नायिकायाः समीपे तिष्ठन् नायकः उपनायिका सम्बन्धी गोत्रादिस्खलनरूपम् अपराधं करोति। अस्याः पुरतः स्थित्वापि अन्यस्याः नाम गृह्णाति। तच्छ्रुत्वा ईर्ष्याकषायितायाः नायिकायाः सोपालम्भपूर्वकम् इदं वचः भवति, यां प्रति त्वम् अनुरक्तचित्तः तत्रैव व्रज, नाम गच्छ। तव वियोगेन कलुषितचरितेन च ममैव निश्वासरोदितव्यानि भवन्तु। ममैव त्वमपि तस्याः वियोगेन आत्मानं मा खेदय इति सा वदति। परन्तु वस्तुतः
तस्याः मनः तथा नास्ति यत् सः तस्याः समीपे गच्छतु इति। अत्र व्रज इति नाम गच्छ इति विधिः वाच्यार्थः, किन्तु व्यङ्ग्यार्थः केवलम् आत्मदुःखवेदनरूपः अस्ति, नाम उपालम्भरूपः, निषेधरूपः नास्ति। व्रज इति विधिस्तु अस्ति वाच्यं, किन्तु गच्छतु इति अपि न, मा गच्छतु इत्यपि न, विधिरपि नास्ति, प्रतिषेधोऽपि नास्ति, व्यङ्ग्यार्थः अत्र, अतः अनुभयरूपः इत्युक्तम्। अत एव उक्तं खलु मूले वाच्यात् प्रतीयमानः दूरे विभेदवान् इति। एवं वाच्यार्थे विधिरूपे प्रतीयमानः अनुभयरूपः भवति इत्यस्य एतदुदाहरणमस्ति।